நாராயணீயம் 91வது தசகம் பக்தியின் சிறப்பு. ஸ்ரீகிருஷ்ண त्वत्पदोपासनमभयतमं बद्धमित्यार्थदृष्टेः मत्स्यार्थस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यं तावत् त्वत्प्रणीतानिह भजनविधिनास्थितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहचित् देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे वयसावर्पयामि जात्यापीह स्वपाकस्वयि निहितमनः कर्म वागीन्द्रियात् प्राणो विश्वं पुनीते न तु विमुखमना त्वत्पदाद् विप्रवर्यः भीतिर्नाम द्वितीयात् भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यदासक्ति बुद्ध्या निरुन्ध्यां माया विद्येतु तस्मिन् पुनरपि न तथा भाति मायादिनाथं तत्वा भक्त्या महत्या सततमनुभजन् ईशभीतिं विजह्यां भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रिय इव जगति श्रीमतां सङ्गमेन तत्सङ्गो देव भूयान् मम खलु सततं तन्मुखादुन्मिषद्भिः तन्माहात्म्यप्रकारैर्भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तावधिकबहुमतिर्जन्म कर्माणि भूयो गायन् श्रेमाणि नामान् यपि ददुभयतः प्रधृतं प्रधृतात्मा उद्यत्तासः कदाचित् कुहचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रणृत्यन् अयि कुरु करुणां लोकबाह्यश्चरेयं भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमतिः त्वन्मयान् यानमानि त्वत्सेवायां हि सिद्धयेन्मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्य अवबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् शुत्रुडाद्यैर्भवसरणिभवैर्वह्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेषु तुष्टि व्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्पन्नकेन्द्रो रदिकशिशिरितेनात्मना सञ्चरेयम् भूतेष्वेषु त्वदैक्य स्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा वित्सु भूयात्युपेक्षा अच्छायां वा समच्छा कुतुकमरुतर श्रद्धया वर्धतां मे त्वत्संसेवी तथापि धृतमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाध्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावलि विवसगतीन् दुःखजाले क्षिपन्ति त्वन्मायामाभिभूमामयि भुवनपते कल्पते तत्प्रशान्तै त्वत्पादे भक्तिरेवे यवददयि विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुष्बलमुदित विवेको हमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं
गुणचरितकथात् युद्भवद्भक्तिभूमा मायामेनां तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशया शेषरोगान् गुरुवायूरप्पा शरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।